श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे षड्विंशत्युत्तरशततमः सर्गः। भरद्वाजाश्रमगमनम्। अनुज्ञातं तु रामेण तद्विमानम् अनुत्तमम् उत्पपातमहामेघः श्वसनेनोद्धतो यथा। पातयित्वा ततश्चक्षुः सर्वतो रघुनन्दनः अब्रवीन्मैथिलीं सीतां रामः शशिनिभाननाम्। कैलासशिखराकारे त्रिकूटशिखरे स्थितां लङ्काम् ईक्षस्व वैदेही निर्मितां विश्वकर्मणा। एतदायोधनं पश्य मांसशोणितकर्दमं हरीणां राक्षसानां च सीते विशसनं महत्। अत्र दत्तवरः सेते प्रमाथी राक्षसेश्वरः तव हेतोर्विशालाक्षि रावणो निहतो मया। कुम्भकर्णोऽत्र निहतः प्रहस्तश्च निशाचरः धूम्राक्षश्चात्र निहतः वानरेण हनूमता। विद्युन्माली हतश्चात्र सुषेणेन महात्मना लक्ष्मणेनेन्द्रजिच्चात्र रावणिः निहतो रणे। अंगदेनात्र निहतः विकटो नाम राक्षसः विरूपाक्षश्च दुर्धर्षः महापार्श्वमहोदरौ। अकम्पनश्च निहतः बलिनोऽन्ये च राक्षसाः अत्र मन्दोदरी नाम भार्या तं पर्यदेवयत्। सपत्नीनां सहस्रेण सहस्रेण परिवारिता एतत्तु दृश्यते तीर्थं समुद्रस्य वरानने। यत्र सागरमुत्तीर्य तां रात्रिम् उषिता वयं एष सेतुः मया बद्धः सागरे सलिलार्णवे। तव हेतोर्विशालाक्षि नलसेतुः सुदुष्करः। पश्य सागरमक्षोभ्यं वैदेहि वरुणालयम् अपारम् अभिगर्जन्तं शङ्खशुक्तिनिषेवितम्। हिरण्यनाभं शैलेन्द्रं काञ्चनं पश्य मैथिली विश्रमार्थं हनुमतः भित्त्वा सागरमुत्थितम्। एतत् कुक्षौ समुद्रस्य स्कन्धावारनिवेशनम् एतत्तु दृश्यते तीर्थं सागरस्य महात्मनः। सेतुबन्ध इति ख्यातं त्रैलोक्येनाभिपूजितं एतत्पवित्रं परमं महापातकनाशनम्। अत्र पूर्वं महादेवः प्रसादम् अकरोत् प्रभुः अत्र राक्षसराजोऽयम् आजगाम विभीषणः। एषा सा दृश्यते सीते किष्किन्धा चित्रकानना
सुग्रीवस्य पुरी रम्या यत्र वाली मया हतः। अथ दृष्ट्वा पुरीं सीता किष्किन्धां वालिपालिताम् अब्रवीत् प्रश्रितं वाक्यं रामं प्रणयसाध्वसा। सुग्रीवप्रियभार्याभिः ताराप्रमुखतो नृपा अन्येषां वानरेन्द्राणां स्त्रीभिः परिवृता ह्यहम्। गन्तुम् इच्छे सहायोध्यां राजधानीं त्वया नघा। एवमुक्तोऽथ वैदेह्या राघवः प्रत्युवाच ताम्। एवमस्त्विति किष्किन्धां प्राप्य संस्थाप्य राघवः विमानं प्रेक्ष्य सुग्रीवं वाक्यमेतदुवाचः। ब्रूहि वानरशार्दूल सर्वान् वानरपुङ्गवान् स्वदारसहिताः सर्वे ह्ययोध्यां यान्तु सीतया। तथा त्वमपि सर्वाभिः स्त्रीभिः सह महाबला अभित्वरस्व सुग्रीव गच्छामः प्लवगेश्वरा। एवमुक्तस्तु सुग्रीवः रामेणामिततेजसा वानराधिपतिः श्रीमान् तैश्च सर्वैः समावृतः प्रविश्यान्तःपुरं शीघ्रं ताराम् उद्वीक्ष्य भाषत। प्रिये त्वं सह नारीभिः वानराणां महात्मनां राघवेणाभ्यनुज्ञाता मैथिली प्रियकाम्यया त्वरत्वम् अभिगच्छामः गृह्य वानरयोषितः। अयोध्यां दर्शयिष्यामः सर्वा दशरथस्त्रियः सुग्रीवस्य वचः श्रुत्वा तारा सर्वाङ्गशोभना आहूय चाब्रवीत् सर्वाः वानराणां तु योषितः। सुग्रीवेणाभ्यनुज्ञाता गन्तुं सर्वैश्च वानरैः मम चापि प्रियं कार्यम् अयोध्या दर्शनेन च। प्रवेशं चापि रामस्य पौरजानपदैः सह विभूतिं चैव सर्वासां स्त्रीणां दशरथस्य च। तारया चाभ्यनुज्ञाताः सर्वा वानरयोषितः नैपथ्यं विधिपूर्वेण कृत्वा चापि प्रदक्षिणम्। अध्यारोहन् विमानं तत् सीतादर्शनकाङ्क्षया ताभिः सहोत्थितं शीघ्रं विमानं प्रेक्ष्य राघवः ऋष्यमूकसमीपे तु वैदेहीं पुनरब्रवीत्। दृश्यते सौ महान् सीते स विद्युदिवतो यदः ऋष्यमूको गिरिश्रेष्ठः काञ्चनैर्धातुभिर्वृतः। अत्राहं वानरेन्द्रेण सुग्रीवेण समागतः समयश्च कृतः सीते वधार्थं वालिनो मया।
येषा सा दृश्यते पम्पा नळिनी चित्रकानना त्वया विहीनो यत्राहं विललापसु दुःखितः अस्यास्तीरे मया दृष्टा शबरी धर्मचारिणी अत्र योजनबाहुश्च कबन्धो निहतो मया दृश्यते च जनस्थाने सीते श्रीमान् वनस्पतिः यत्र युद्धं महद्वृत्तं तव हेतोर्विलासिनी रावणस्य नृशंसस्य जटायोश्च महात्मनः खरश्च निहतो यत्र दूषणश्च निपातितः त्रिशिराश्च महावीर्यः मया बाणैरजिह्मगैः एतत् तदाश्रमपदम् अस्माकं वरवर्णिनि पर्णशाला तथा चित्रा दृश्यते शुभदर्शना यत्र त्वं राक्षसेन्द्रेण रावणेन हृता बलात् एषा गोदावरी रम्या प्रसन्नसलिला शिवा अगस्त्यस्याश्रमो ह्येषः दृश्यते पश्य मैथिली दीप्तश्चैवाश्रमो ह्येषः सुतीक्ष्णस्य महात्मनः वैदेही दृश्यते चात्र शरभङ्गाश्रमो महान् उपयातः सहस्राक्षः यत्र शक्रः पुरन्दरः अस्मिन् देशे महाकायः विराधो निहतो मया ये ते हि तापसा वासाः दृश्यन्ते तनुमध्यमे अत्रिः कुलपतिर्यत्र सूर्यवैश्वानरप्रभः अत्र सीते त्वया दृष्टा तापसी धर्मचारिणी असौ सुतनुशैलेन्द्रः चित्रकूटः प्रकाशते यत्र मां कैकयीपुत्रः प्रसादयितुमागतः एषा सा यमुना दूरात् दृश्यते चित्रकानना भरद्वाजाश्रमो यत्र श्रीमान् येष प्रकाशते एषा त्रिपथगा गङ्गा दृश्यते वरवर्णिनी नानाद्विजगणाकीर्णा सम्प्रपुष्पितकानना शृङ्गिबेरपुरं चैततु गुहो यत्र समागतः एषा सा दृश्यते सीते सरयूर्यूपमालिनी नानातरुशताकीर्णा सम्प्रपुष्पितकानना एषा सा दृश्यते योध्या राजधानी पितुर्मम अयोध्यां कुरु वैदेही प्रणामं पुनरागता ततस्ते वानराः सर्वे राक्षसश्च विभीषणः उत्पत्योत्पत्य ददृशुः तां पुरीं शुभदर्शनाम् ततस्तु तां पाण्डुरहर्म्यमालिनीं विशालकक्ष्यां गजवाजिसङ्कुलाम् पुरीमयोध्यां ददृशुः प्लवङ्गमाः पुरीं महेन्द्रस्य यथामरावतीम्
इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 26 सर्गः।